नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः तिङन्तप्रकरणान्तर्गते अदादिप्रकरणे अद्य 31-द्विशततमे पाठे भवतां स्वागतम् अस्ति। विगते पाठे ईरगतौ कंपने च इति धातोः किंच ईडस्तुतौ इति धातोः द्वयोरपि धात्वोः सर्वेषु लकारेषु रूपाणि निगदितानि। ततः अग्रे ईश ऐश्वर्ये इति धातुम् आरभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। एते धातवः अनुदात्तेतः सन्ति, अनुदात्तेत्वात् आत्मनेपदिनः सन्ति। ईश धातोः लटि लकारे रूपाणि। प्रथम पुरुषैकवचने लटः स्थाने तादेशे शपि शपो लुकि ईश त तेः एत्वे ईश ते। ईश धातोः शकारः तालव्यः वर्तते। तस्य तालव्यस्य शकारस्य स्थाने मूर्धन्यादेशो भवति। किमस्ति सूत्रम्? व्रश्च भ्रश्च श्रीज मृज यज राज राजच्छशां शः। तालव्य शकारस्य झलि परे पदान्ते च मूर्धन्यादेशो भवति। अत्र झल् परः वर्तते तकारः, तस्मिन् परे शकारस्य मूर्धन्यशकारादेशे मूर्धन्यशकारयोगे तकारस्य ष्टुत्वे टकारे रूपं सिद्धम् ईष्टे। अस्य रूपस्य प्रयोगः अस्ति शब्दरत्ने मंगलाचरणे दातुं सकलमभीष्टं फलमीष्टे यत्कृपा दृष्टिः। ईष्टे लटि लकारे प्रथम पुरुषैकवचने रूपम्। लटि लकारे अन्यानि रूपाणि भवन्ति। ईष्टे ईशाते ईशते। मध्यम पुरुषैकवचने ईशिषे इदागमो भवति। केन सूत्रेण? ईशः से ईडजनोर्ध्वे च अभ्यां सूत्राभ्यां द्वयोः सूत्रयोः संहत्य एकदैव अर्थः कृतः। किम्? ईषीड्जनानां स्वेद्भयोः सार्वधातुकयोः इडागमो भवति। तेन लटि लकारे से प्रत्ययस्य द्वे प्रत्ययस्य च लोटि लकारे च स्वप्रत्ययस्य ध्वं प्रत्ययस्य च एकदेश विकृतस्य अनन्यत्वात् इडागमो भवति। मध्यम पुरुषैकवचने किं रूपम्? ईशिषे ईशाथे ईशिध्वे ईशे ईश्वहे ईश्महे इति रूपाणि। ईश्वर शब्दः अस्मादेव धातोः सिद्ध्यति। ईश धातोः वरचि प्रत्यये कृते ईश्वर शब्दः सिद्ध्यति। ईश शब्दः अपि ईशः अचि प्रत्यये ईशः वरचि प्रत्यये ईश्वरः। लिटि लकारे किं भविष्यति? वदन्तु। लिटि लकारे आम् प्रत्ययो भविष्यति। निजादेश्च गुरुमतो नृच्छः। आमः इति लिटो लुकि क्रीं लिट् भू लिट् अस् लिट्
इत्येतेषां त्रयाणाम् अनुप्रयोगे क्रीलिट् इत्यनुप्रयोगपक्षे किं रूपं सिद्ध्यति? ईशान चक्रे। भूलिट् इत्यनुप्रयोगपक्षे ईशां बभूव। असलिट् इत्यनुप्रयोगपक्षे ईशामास। लुटि ईशिता तासः इडागमे सेट धातुः वर्तते। ईशिता ईशितारौ ईशितारः। ईशितासे ईशितासाथे ईशिताद्वे। ईशिताहे ईशितास्वहे ईशितास्महे। लृटि ईशिष्यते ईशिष्येते ईशिष्यन्ते। ईशिष्यसे ईशिष्येते ईशिष्यद्वे। ईशिष्ये ईशिष्यावहे ईशिष्यामहे। लोटि लडबत मध्यम पुरुषैक वचने मध्यम पुरुष बहुवचने च इडागमे रूपाणि भवन्ति। ईष्टाम ईशाताम ईशताम। ईशिष्व ईशाथाम ईशिध्वम। ईशै ईशावहै ईशामहै। लङि सेतु वर्तते एव न तत्र दुथास् वर्तते। मध्यम पुरुष बहुवचने ध्वम वर्तते परंतु तस्य इडागमो न भवति विकृतिग्रहणेन प्रकृतेः अग्रहणात्। अतः रूपाणि भवन्ति ऐष्ट ऐशाताम् ऐशत। ऐष्ठाः ऐशाथाम् ऐढ्वम्। ऐषि ऐष्वहि ऐष्महि। विधिलिंगि सियुडागमे तथयोः सुडागमे द्वयोः सकारयोः लिंगः सलोपोऽनन्त्यस्य इति लोपे वलिपरे इयः यकारलोपे रूपाणि भवन्ति। ईशीत ईशीयाताम् ईशीरन्। ईशीथाः ईशीयाथाम् ईशीध्वम्। ईशीय ईशीवहि ईशीमहि। आशीर्लिंगि स्युडागम विशिष्टस्य प्रत्ययस्य इडागमे आर्धातुके सेड् बलादेः इत्यनेन रूपाणि भवन्ति। ईशिशिष्ट ईशिशीयास्ताम् ईशिशीरन्। ईशिशिष्ठाः ईशिशीयास्थाम् ईशिशीध्वम्। ईशिशीय ईशिशीवहि ईशिशीमहि। लुङ् लकारे क्लेः सिचि सिचः इडागमे धातोः आडागमे आटश्च इति वृद्धौ रूपाणि भवन्ति। ऐशिष्ट ऐशिषाताम् ऐशिषत। ऐशिष्ठाः ऐशिषाथाम् ऐशिध्वम् ऐशिध्वम्। ऐशिषि ऐशिष्वहि ऐशिष्महि। लृङि लकारे स्य प्रत्ययस्य इडागमे ऐशिष्यत ऐशिष्येताम् ऐशिष्यन्त। ऐशिष्यथाः ऐशिष्येथाम् ऐशिष्यध्वम्। ऐशिष्ये ऐशिष्यावहि ऐशिष्यामहि। एवं ईश धातोः रूपाणि साधितानि। ग्रन्थे रूपाणि कानिचन उक्तानि। कानि? ईष्टे लटि प्रथम पुरुषैक वचने। ईशिषे मध्यम पुरुषैक वचने इडागमं दर्शयितुम्। ईशिध्वे मध्यम पुरुष बहुवचने इडागमं दर्शयितुम्। अन्यानि सर्वाणि रूपाणि स्वयं ऊहनीयानि ईड् धातुवत्। अग्रे धातुरस्ति आस उपवेशने। उपवेशने आसने आसनग्रहणे अर्थे अयं धातुः। आसन शब्दोपि अस्मादेव धातुः। प्रक्रियायां कश्चन विशेषो नास्ति। लटि तादि
ताद्यादेशे शपि शपो लुकि तेरे त्वे रूपाणि सिद्ध्यन्ति आस्ते आसाते आसते आस्से आसाथे आध्वे आसे आस्महे आस्महे द्वे परतः सकारस्य लोपो भवति धीच। लिटि लकारे यद्यपि आस धातुः इजादिः नास्ति तथापि लिटि परतः आम प्रत्ययो भवति। तदर्थं सूत्रं स्मारयति दयायासश्च अनेन सूत्रेण लिटि आम भवति। दया धातोः आस धातोः अय धातोश्च दय अय आस एभ्यः त्रिभ्यः धातुभ्यः लिटि परे आम प्रत्ययो भवति। आमः इति लिटो लुग् भवति। क्रिञ्चानुप्रयुज्यते लिटि इति क्रिलिट् भूर्लिट् अस्लिट् इत्येतेषाम् अनुप्रयोगो भवति। आम प्रत्यय प्रकृतिभूतः धातुः आत्मनेपदी वर्तते अतः ङित्वात् उभयपदे प्राप्ते क्रिय धातोः आम प्रत्ययवत् क्रियोनुप्रयोगस्य इत्यनेन आम प्रत्यय प्रकृतिवत् आत्मनेपदम् एव भवति। तेन आशधातोः लिटि क्रिलिट् इत्यनुप्रयोगपक्षे रूपं भवति। आशाञ्चक्रे आशाञ्चक्राते आशाञ्चक्रिरे आशाञ्चक्रिषे आशाञ्चक्राथे आशाञ्चक्रिड्वे आशाञ्चक्रे आशाञ्चक्रिवहे आशाञ्चक्रिमहे। भूलिट् इत्यनुप्रयोग पक्षे आसां बभूव अश्लिट् इत्यनुप्रयोग पक्षे आसामास। लुटि आसिता आसितारौ आसितारः आसितासे आसितासाते आसिताद्वे आसिताहे आसितास्महे आसितास्महे। नृटि आशिष्यते आशिष्येते आशिष्यन्ते आशिष्यसे आशिष्येथे आशिष्यद्वे आशिष्ये आशिष्यावहे आशिष्यामहे। लोटि आस्ताम आसाताम आसताम आस्व आसाताम आध्वम आसै आसावहै आसामहै। लङि आडागमे आटः आकारस्य धातोश्च आकारस्य वृद्धौ आकारः एकादेशः। अतः लङि लकारे रूपाणि भवन्ति आस्त आसाताम आसत आस्थाः आसाथाम आध्वम आसि आस्वहि आस्महि। विधिलिङ्गि जानन्ति प्रक्रियां प्रत्ययस्य स्युडागमे तकारथकारयोः सुडागमे उभयोः सकारयोः लिङ्गः सलोपोऽनन्त्यस्य इति लोपे वलिपरे यः इकः यकारस्यापि लोपे रूपाणि भवन्ति। आसीत आसीयाताम् आसीरन् आसीथाः आसीयाथाम् आसीध्वम् आसीय आसीवहि आसीमहि। आसीत इति प्रयोगः वर्तते। सद्भिरेव सहासीत सद्भिः कुर्वीत संगतिं सद्भिर्विवादं मैत्रीं च नासद्भिः किंचिदाचरेत्। सद्भिः एव सह आसीत आसितव्यं सद्भिरेव सह सद्भिरेव सह संगतिं कुर्वीत संगतिः कर्तव्या। सद्भिरेव विवादोपि कर्तव्यः। यदि विवादः कर्तव्यः तर्हि विवादोपि सद्भिरेव सह कर्तव्यः। सद्भिर्विवादे काचित् हानिर्नास्ति। मैत्रीं च मैत्री
अपि यदि विधेया तर्हि सद्भिरेव विधेया। असद्भिः किंचिदपि न कार्यम्, असद्भिः सह न आशितव्यम्, असद्भिः सह न संगतिर्विधेया, असद्भिः सह विवादस्तु सर्वथैव न विधेयः। मैत्री अपि असद्भिः सह न कर्तव्या। तत्र आसीत आस् धातोः विधिलिङ्गि प्रयोगः प्रथमपुरुषैकवचने। आशीर्लिङ्गि स्युडागम विशिष्टस्य प्रत्ययस्य इडागमे रूपाणि भवन्ति। आशिशिष्ट, आशिषीयास्ताम्, आशिषीरन्, आशिशिष्ठाः, आशिषीयास्थाम्, आशिषीध्वम्, आशिषीय, आशिषीवहि, आशिषीमहि। लुङि लकारे क्लेः सिचि सिचः इडागमे आडागमे धातोः आटश्च इति वृद्धौ उभयोः आकारयोः एकः आकारादेशः। रूपाणि भवन्ति आशिष्ट, आशिषाताम्, आशिषत, आशिष्ठाः, आशिषाथाम्, आशिध्वम्, आशिध्वम्, आशिषि, आशिष्वहि, आशिष्महि। लिङि आशिष्यत, आशिष्येताम्, आशिष्यन्त, आशिष्यथाः, आशिष्येथाम्, आशिष्यध्वम्, आशिष्ये, आशिष्यावहि, आशिष्यामहि। कानिचन रूपाणि अत्र लिखितानि आस्ते। लटि प्रथम पुरुषैकवचने दयायासश्च आम् प्रत्यय विधायकं सूत्रं स्मारितम्। आसानचक्रे क्रीलिट इत्यनुप्रयोग पक्षे लिटि लकारे प्रथम पुरुषैकवचने, आस्व लोटि लकारे मध्यम पुरुषैकवचने, आध्वम मध्यम पुरुष बहुवचने, आशिष्ट लुङि लकारे प्रथम पुरुषैकवचने रूपम्। एतानि रूपाणि लिखितानि। अग्रे धातुरस्ति आङः शासु इच्छायाम्। इच्छायाम् अर्थे आङ् पूर्वकः शास धातुः वर्तते उदित। अस्य धातोः प्रयोगः प्रायेण आङ् पूर्वकस्य भवति। प्रायेण अग्रे लिखितम् अपि आङ् पूर्वकत्वं प्रायिकम्। अर्थात् क्वचित् आङ् भिन्नः अपि उपसर्गः अस्मात् धातोः पूर्वः प्रयुज्यते। यथा तेन नमो वाकं प्रशास्महे इति सिद्धम्। उत्तररामचरिते महाकविना भवभूतिना प्रयोगः कृतो वर्तते। नमो वाकं प्रशास्महे। नमः इति वाकं वचनं प्रशास्महे उच्चारयामः कुर्मः। नमः इति वचनं प्रयुञ्ज्महे। नमस्कारं कुर्मः इत्यर्थः। नमो वाकं प्रशास्महे इत्यस्य अर्थः नमस्कारं कुर्मः, नमस्कारवचनम् उच्चारयामः। प्रायः शास धातोः प्रयोगः आङ् पूर्वकस्य भवति। अतएव उक्तम् आङ्ः शासु इच्छायाम्। अर्थः वर्तते इच्छा, आशा। रूपाणि यथा आस् धातोः तथैव अस्यापि आङ् पूर्वकस्य एव रूपाणि उच्चारणीयानि। आशास्ते अर्थात इच्छति, आशां करोति। आशास्ते, आशासाते, आशासते, आशास्ये, आशासाथे, आशाध्वे, आशास्ये, आशास्वहे, आशास्महे। व्यवहारे आशासे इति
मध्यम पुरुषैकवचने प्रायः जनाः प्रयोगं कुर्वन्ति। अहम् आशासे, वयम् आशास्महे इति अनयोः शब्दयोः उत्तमपुरुषैकवचनस्य उत्तमपुरुषबहुवचनस्य च तिङन्तस्य प्रयोगः जनाः बाहुल्येन कुर्वन्ति। लटिलकारे रूपाणि उक्तानि। लिटिलकारे अस्य तु आम् नास्ति, कास् प्रत्ययादाम मन्त्रे लिटि इत्यनेनापि नास्ति। नायं काशधातुः न च प्रत्ययान्तः नापि अनेकाच्, कास्यनेकाच आं वक्तव्यः इति वार्तिकेन अनेकाचः भवति। आङ् इति तु उपसर्गः अस्ति, धातुः नास्ति। धातुः तु शास् इति वर्तते। दयायासश्च इत्यनेनापि नास्ति। दयधातोः अयधातोः आसधातोश्च भवति, अयं तु शासधातुः अस्ति। इजादेश्च गुरुमतो नृच्छः इत्यनेनापि नास्ति, इजादिः नास्ति। अतः लिटिलकारे शासधातोः द्वित्वे शशासे इति प्रयोगे आङ् इत्युपसर्गयोगे रूपाणि भवन्ति। आशशासे, आशशासाते, आशशासिरे, आशशासिषे, आशशासाथे, आशशासिध्वे, आशशास्ये, आशशासिवहे, आशशासिमहे। लुटि आशासिता, आशासितारौ, आशासितारः, आशासितासे, आशासितासाथे, आशासिताद्वे, आशासिता उत्तम पुरुषैकवचने वक्तव्यम्। आशासिताहे, आशासितास्महे, आशासितास्महे। लिटि आशासिष्यते, आशाशिष्येते, आशाशिष्यन्ते, आशाशिष्यसे, आशाशिष्यसे, आशाशिष्येथे, आशाशिष्यद्वे, आशाशिष्ये, आशाशिष्यावहे, आशाशिष्यामहे। लोटी लडबत आशास्ताम, आशासाताम, आशासताम, आशास्व, आशासाथाम, आशाध्वम, आशासै, आशासास्वहै, आशासावहै, आशासामहै। आडागमो भवति सर्वेषु प्रत्ययेषु, अतः आशासावहै। लङि आडागमे धातोः रूपं शास् धातोः रूपं भवति आशास्त। तत्र आङ् इत्युपसर्गयोगे सवर्णदीर्घे आशास्त। आशास्त, आशासाताम्, आशासत, आशास्थाः, आशासाथाम्, आशासाध्वम्, आशासि, आशास्वहि, आशास्महि। विधिलिङ्गि आशासीत, आशासीयाताम्, आशासीरन्, आशासीथाः, आशासीयाथाम्, आशासीध्वम्, आशासीय, आशासीवहि, आशासीमहि। आशीर्लिङ्गि आशाशिशिष्ट, आशाशिषीयास्ताम्, आशाशिषीरन्, आशाशिशिष्ठाः, आशाशिषीयास्थाम्, आशाशिषीध्वम्, आशाशिषीय, आशाशिषीवहि, आशाशिषीमहि। लुङि सिचः इडागमे आशाशिष्ट, आशाशिषाताम्, आशाशिषत, आशाशिष्ठाः, आशाशिषाथाम्, आशासिध्वम्, आशासिध्वम्, आशाशिषि, आशाशिष्वहि, आशाशिष्महि। लृङि
आशासिष्यत आशासिष्येताम् आशासिष्यन्त आशासिष्यथाः आशासिष्येथाम् आशासिष्यध्वम् आशासिष्ये आशासिष्यावहि आशासिष्यामहि। ग्रंथे लिखितानि कानिचन रूपाणि आशास्ते आशासाते लटि लकारे प्रथम पुरुष एक वचने प्रथम पुरुष द्विवचने च आंग पूर्वकत्वं प्रायिकम् उक्तमेव प्रायः आंग पूर्वकस्य प्रयोगो भवति क्वचित् अन्योपसर्गपूर्वकस्यापि तेन नमो वाकं प्रशास्महे इति भवभूतिवचनं सिद्धम्। अन्यानि सर्वाणि रूपाणि उक्तानि भवतु अत्र पाठविरामः। ओम शांति शांति शांति।